भगवद्गीதை द्वितीय अध्यायः 18 श्लोकम् अंदवन्द इमे देहा नित्यस्युग्धा शरीरिणः अनाचिनो अभ्रमेयस्य तस्मायुत्यस्व भारत ययेनं वेति हन्तारं यच्चैनं मन्यते हतम् उपौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदाविनाशिनं नित्यं येनमजम् अव्ययं कथं न पुरुषः पार्थ कं खादयति हन्तिकम् वाशांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तदा शरीराणि विहाय जीर्णानि यन्यानि संयाति नवानि देहि नैनं चिन्तन्ति शस्त्राणि नैनं दहति भावकः न चैनं क्लेदयन्त्याभो न चोषयति मारुतः अच्छेद्योयमहात्योय मक्लेद्यो अचोषयेव च नित्यसर्वगतस्थाणो रचलोऽयं सनातनः अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुचोषयितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतम् तथापि त्वं महाभागो नैवं चोषयितुमर्हसि जातस्य हि ध्रुवो मृत्यो ध्रुवं जन्म मृतस्य च तस्मादपरिहार्ये अर्थे न त्वं चोषयितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आचार्यवत् पश्यति कच्चिदेन माश्चर्यवत् वदति तथैव चान्यः आश्चर्यवश्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित् देहि नित्यम् अवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं चोषयितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्यात् युद्धात् श्रेयो अन्यत् क्षत्रियस्य न विद्यते यदृच्छया शोभवर्णं स्वर्गद्वारमभावृतं सुखिनः क्षत्रिया भारत लभन्ते युद्धमीदृशम् अथ चेद्वामिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा भावं भवाप्स्यसि अकीर्तिं चाभिभूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य चाकीर्तिर्मरणादतिरिच्यते भयात्रणादु भरतं मंस्यन्ते द्वामहारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम्।